हरिः ओम्। गणानाम् त्वा गणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवेद दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च वर्षपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचायहम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः जानम्। आपातालनभस्तरान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोराप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन्। ध्याये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः। कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः। त्र्यक्षा रुद्राक्षमालासु ललितमुषशाम्भवामूर्तिभेदाः। रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतो वैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुपदे नमः। या तैषः शिवतमा शिवम् बभूवदे धनुः। शिवा शरव्या यातभतया न रुद्रमृडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी। त्वया नस्तनुभाषन्तमया गिरिशन्ताभिजागसीः। यामिषम् गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्वताम् कुरुमाहिकुम् श्रीपुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक्। अहीकुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दीक्षुः श्रिताः सहस्रशो वैशाखुम् हेरयीमहे। असंयोभसर्पतिनीलग्रीभो विलोहितः। उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः।
प्रमञ्चधन्वनस्त्वमुभयोरात्मियोज्याम् याश्च देहस्त इषवः पराता भगवो भवा अवदत्य धनुस्वरम् सहस्राक्षसते शुधे निशील्य श्रीयानाम् मुखा शिवो नः सुमना भव विद्यम् धनः कपद्दिनो विशल्यो वानवागुम्भुता अनेशन्धस्येषव आभुरस्य निषङ्गधिः याते हेतर्मेढुष्टमहस्ते बभूव ते धनुः स यास्मानुविश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् नवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो ययुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय श्रीराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिजाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः स्वस्मिञ्जराय श्रीमते पथीनाम् पतये नमो नमो बभ्रुजाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्येत्यै जगताम् पतये नमो नमो रुद्राय तकाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय पतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भवन्तये वारिवस्तुताय औषधीनाम् पतये नमो नम उच्चैर्भोगाय कन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण युधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निजेदवे परिचरायारण्यानाम् पतये नमो नमः श्रुकामिभ्यो जिघागुम् सद्भ्यो विष्णदाम् पतये नमो नमो शिवद्भ्यो नक्तञ्जलभ्यः प्रकुन्दानाम् पतये नमो नम उष्णीषिणे गिरिजराय पुरुञ्चानाम् पतये नमो नमः गिरिमभ्यो धन्वामिभ्यश्च वो नमो नमः आतङ्कानेभ्यः प्रतितधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्वभाभ्यः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगनाभ्यस्तृकुम्भतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः कर्तृभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधानेभ्यश्च वो नमो नम इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्च निभ्यश्च वो नमो नमः यशपदिभ्यश्च वो नमः
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तये च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेधुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊन्याय च वस्त्रन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो उर्भर्याय च खल्याय च नमः श्रोत्याय च प्रधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरधाय च नमः शूराय चामभिन्नते च नमो धर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निहङ्गिने च सुधिमते च नमः तीक्ष्णे सवेदायुधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पक्षाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च भक्ष्याय च नमो वर्ष्याय च भर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रवरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः शिष्याय च भेण्याय च नमः शिखत्याय च प्रवाह्याय च नमयिरण्याय च प्रवत्स्याय च नमः क्रिगंशिलाय च क्षयणाय च नमः प्रवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः शल्याय च गेष्ट्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आतुलय्याय च निवेष्ट्याय च नमः पागन्धव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च लभ्याय च नमः ऊर्याय च धूर्याय च नमः पन्याय च वन्नसज्जाय च नमो मकरमाणाय चाभिघ्नते च नमः आक्षितते च प्रक्षितते च नमो वह्विरेभ्यो देवानागुम्हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्धत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवर्गेभ्यः द्रापे अन्धसस्पते नरुद्धन्नीललोहिता येषाम् मरुषाणामेषाम् पशूनाम् माधेर्माधोमो येषाम् किञ्चनाममत याते रुद्रशिवातनोः शिवाभिस्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृजीवसे इमागम् रुद्राय तमसेकभर्जिने क्षयद्वीराय प्रभरामहे मद्यम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पृष्टम् ग्रामे अस्मिन्ननातुरम् मृणाना रुद्रोतनामयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायजेभिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमानमुक्षितम् मानोधीः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानसोकेतनये मान आयुषिमानो गोषुमानो अस्येषुवीरिषः वीरान्मानो रुद्रभागिनोमधीर्हविष्मन्तो नमसा विधेमते
आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षाजलोऽधिजदेव ब्रूह्यथा जनः शर्मयच्छद्विवर्हाः स्तुहि श्रुतङ्गर्तसंयुवानम् मृगन्न भीममुपहर्तुमुग्रम् मुरुडाजहित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु धेनाः परिणो रुद्रस्य हेतुर्वृणत्वपरित्रेषस्य दुर्मतिरघायोः अवस्थिता मघवध्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय मीढुष्टमधिवतमधिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचरपिनाकम् बिभ्रतागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागुम् सहस्रयोजने मधन्वानि तन्मसि अस्मिन्महत्यन्धवेऽन्तरिक्षे भवा अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्रमाचलाः नीलग्रीवास्य दिगण्ठादिवगुम् रुद्रागुपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कभर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् अधिरक्षय ऐलभृगायव्युधः ये तीर्थानि प्रचरन्ति शृगावन्तानि हङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामह्नम् वारो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोदेचेर्दशोर्ध्वास्तेभ्यो नभस्ते नो मृडयम् तदेयम् विश्वायश्च नोऽग्नेचिरम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतम् पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः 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 विष्णो सजाषसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे बाणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे युक्तम् च महाधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च महोजश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनोश्च मे जन्म च मे वन्म च मेऽङ्गानि च मे स्वानि च मे पुरोवंशि च मे शरीराणि च मे ज्येष्ठम् च महाधिपत्यम् च मे मन्युश्च मे भावश्च मे वश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राभिया च मे बुद्धम् च मे बुद्धिश्च मे भक्तिम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे कृषिश्च मे क्रीडा च मे बोधश्च मे जातम् च मे जनिष्यमानम् च मे सूक्तम् च मे सुहृदम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च
मे सुखम् च मे सुपथम् च मर्धम् च मर्धिश्च मे क्लुप्तम् च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे च मे मयश्च मे प्रियम् च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे क्षीरम् च मे लयश्च मृतम् च मे मृतम् च मे यक्ष्मम् च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे न मित्रम् च मे भयम् च मे सुखम् च मे शयनम् च मे शोषा च मे सुदिनम् च मे ऊर्च मे सौरुदा च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सद्भिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रम् च मौद्धृज्यम् च मे दयश्च मे राजश्च मे पुष्पम् च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णम् च मे पूर्णतरम् च मे क्षिश्च मे कूजवाश्च मे अन्नम् च मे क्षृश्च मे व्रीहयश्च मे जवाश्च मे माघाश्च मे किलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नभश्च मे श्यामाकाश्च मे जीवानाश्च मे अस्माच मे मृत्तिकाच मे घरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यम् च मे यश्च मे शीलम् च मे त्रपुश्च मे श्यामम् च मे लोहम् च मे अग्निश्च आपश्च मे विरुधश्च मौषधयश्च मे कृष्णभज्यम् च मे कृष्णभज्यम् च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे वृत्तिश्च मे भूतम् च मे भूतिश्च मे वसु च मे वसुतिश्च मे कर्म च मे शक्तिश्च मेऽर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूजा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विश्वश्च म इन्द्रश्च मे श्वनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षम् च म इन्द्रश्च मे ज्योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अपुंसश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपापुंसश्च मेऽन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रजनश्च मे वैश्वदेवश्च मे धमश्च मे वैश्वानरश्च म रुद्राश्च मे दिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भूष्णश्च मे पात्रीपदश्च मे हानियोजनश्च मे सिद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सुजश्च मे जमजाश्च मे ग्रावाणश्च मे स्वरवश्च मौवरवाश्च मे धिषमणे च मे द्रोणकलशश्च मे वायुव्यानि च मे बोधवच्च म आघमनीयश्च म आग्नेयेद्धम् च मे हविर्धानम् च मे गृहाश्च मे सदश्च मे पुरोराजाश्च मे वजनाश्च मे वमृधश्च मे स्वनागारश्च मे अग्निश्च मे धर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे ज्योश्च मे चत्वरीरङ्गुलयोधिश्च मे यज्ञेन कल्पन्तामृश्च मे साम च मे सोमश्च मे ययुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतम् च मे होरात्रयोर्दृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रियविश्च मे प्रियवी च मे नित्यवाच्च मे नित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाच्च मे तुल्यौही च मे वष्टवा च मे वष्टौही च मुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे लड्वान् च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पताम् ज्ञानायज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ये
एकाच मे तिस्रश्च मे पञ्चज मे सप्तज मे नवज मे एकादशज मे त्रयोदशज मे पञ्चदशज मे सप्तदशज मे नवदशज मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिविंशतिश्च मे त्रयस्त्रिविंशतिश्च मे चतुस्रश्च मे अष्टौच मे द्वादशच मे षोडशच मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिविंशतिश्च मे षट्त्रिविंशतिश्च मे चत्वारिविंशतिश्च मे चतुश्चत्वारिविंशतिश्च मे अष्टाचत्वारिविंशतिश्च मे वाजश्च प्रथमश्च पितश्च क्रतुश्च समश्च मूर्धानम्यश्च भौवनश्च भुवनश्चाधिपतिश्च ृहस्पतिर्बृहस्पतिरुक्षामदानिपुंसिषद्विश्ये देवासोऽवाजः पृथिर्मनमाहिंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतेम् देवेभ्यो वाचमुद्यासम् शुश्रूषेण्याम् मनुष्येभ्यः सम्मा देवावन्तु शोभायै पितरो मम बन्धो ॐ शान्तिः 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 तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् छन्दास्तु द्विपदे सञ्जतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिम् विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः विदन्धेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामद शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भो विमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः अबध्नम् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषराज्यम्